Ladies and gentlemen, put your hands together to welcome on stage the professional team of Vasundhara Academy for Performing Arts, accompanied by its founder and guru, Vasundhara Gupta. वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकैक भावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकं यदर्पितं सदर्पितं नवान्न धान्य निर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातिकृत विजातिकृत स्वनिष्ठ भेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्य निष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात विग्रहम्। ॐ गं गणपतये नमः। नमामि तं विनायकम् सरत्महेम घण्टिकानि नादनूपुरस्वनैः मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमिद्दधोङ्गधोङ्ग धै धै शब्दतो विनायकः शशाङ्खशेखर प्रहृष्य नृत्यति। गणपतये नमः। भक्ति प्रवणश्चराचर गुरो स्तोत्रं गणेशाष्टकम् शुद्धः संयत चेतसा यदि पठेत् नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तडागाः कामनानां कथा स्यातां तत्परिचारिके किल तडागाः कामनानां कथा स्यातां तत्परिचारिके किल तडागाः कामनानां कथा। इति श्रीरुद्रयामलोक्तो गणेशस्तवराजः सम्पूर्णः